नमस्कारः मित्राणि। अस्माकं गृहस्य दसरा पुत्तलिका प्रदर्शनं, दसरा गोम्बे प्रदर्शनं कथम् अस्ति इति वयं पश्यामः। प्रथमतया उपरि देव्याः पुत्तलिकाः, गायत्री देवी, अन्नपूर्णेश्वरी, राजराजेश्वरी, मीनाक्षी, करमार्यम्मन्, दुर्गा इत्यादि, भारतमाता, स्वर्णगौरी इत्यादिकान् वयं पश्यामः। तस्मात् अग्रे अष्टलक्ष्मीपुत्तलिकाः, तत्रापि स्वर्णगौरी, शिवकुटुम्बस्य एकरूपं सर्वं तत्र द्रष्टुं शक्नुमः। तदनन्तरं मत्स्यकूर्मवराह नृसिंह, वामन परशुराम, श्रीराम, बलराम, कृष्ण, कल्कि इति 10 अवताररूपाणि। तदनन्तरं सुब्रह्मण्यस्य आरुपडैवीडु इति यद् द्रविडक्षेत्रे तमिळुनाडुप्रदेशे यद्वर्तते, तत्रत्य षण्मुखस्य 6 स्थलानि, पळनि, स्वामिमलै इत्यादयः अत्र द्रष्टुं शक्नुमः। तत्र अव्वय्यार् इति स्वामिनः सुब्रह्मण्यस्य एकलीलां दर्शयितुं सः उपरि जम्बीरवृक्षस्य उपरि सुब्रह्मण्यः अस्ति। तत्र सः यद् उष्णम् अवश्यं वा अनुष्णम् अवश्यं वा इति पृच्छन् अस्ति। तमिळुभाषायां शुट्टपळं वेणुमा, शुडादपळं वेणुमा इति कथ्यते। तादृश एक कथनं सः सुब्रह्मण्यः गोपालकरूपेण तत्र दर्शयति। अपि च सुन्दरेश्वरस्य, नन्दिनी इत्यादयः गावानां वयं दर्शनं कुर्मः। तत्रैव विनायकस्य भिन्नरूपाणि, ये वाद्यान् वादयन्तः सः, तानपि वयं पश्यामः। तस्मात् अधः ईश्वरस्य, शिवस्य भिन्नरूपाणि, तस्य लीलानां प्रदर्शनम्। अत्र लक्ष्मी कुबेरौ मिलित्वा यज्ञं कुरुते। तेभ्यः शिवः ऐश्वर्यं ददाति। तादृश एकं पुत्तलिका दर्शनम्। अत्र तिरुवण्णामलै अग्नि ईश्वरस्य इत्युक्ते अरुणाचलेश्वरस्य, तस्य पत्नी अपितकुशलाम्बायाः च दर्शनं। तत्रैव लिङ्गानां, शिवलिङ्गानां दर्शनं वयं प्राप्नुमः। विनायकः अपि अस्ति। सः अस्माकं मन्दिरस्य विनायकप्रतिमायाः प्रतिरूपं वर्तते, दक्षिणामूर्तिस्वरूपं। तदनन्तरं मीनाक्षी सुन्दरेश्वर विवाहमहोत्सवस्य एकं तत्र पुत्तलिकां वयं पश्यामः। अत्र मदुरै इति तमिळ्नाडु क्षेत्रस्य एका कथा वर्तते। तत्र एका वयोवृद्धा आसीत्। सा पुट्टु इति कतिचन पक्वं सा पाचकं करोति स्म। तस्याः कथा। मदुरैनगरं गच्छामः चेत् तत्र मदुरै मीनाक्षी मन्दिरे चित्रणं दृश्यते। सः चित्रः अपि च मार्कण्डेयः, वयं मार्कण्डेयमहाभाग
सप्तकल्पान्तजीवन आयुरारोग्य ऐश्वर्यं देहि मे मुनिपुङ्गव इति यं प्रार्थयामः सः तत्र शिवलिङ्गम् आलिङ्गनं करोति। शिवः यमान्तकः भूत्वा तत्र यमस्य अन्त्यं करोति। तादृशदृश्यं पश्यामः। शिवपार्वत्योः अन्योन्यरूपम् एकस्मिन् एव रूपे अर्धनारीश्वरः। तदनन्तरम् ईश्वरस्य पाशुपतास्त्रप्रदानम् अर्जुनाय। तत्र किरिः यद्वर्तते तद् अर्जुनाय मारितः भवति। तादृशरूपं नृसिंहस्वामिनः वयं दर्शनं कुर्मः। नृसिंहः प्रह्लादः इत्यादयः तत्र दर्शनं तदनन्तरम् आद्यन्तप्रभुः गणेशस्य हनुमतस्य उभयोः मिलित्वा एकं रूपम् आदि अन्त्य आद्यन्त्यप्रभुः इति। चलुवनारायण कीदृशसुन्दररूपं। वैरमुडी चलुवनारायण इति कर्नाटके मेलुकोटे प्रदेशे यः सुन्दरनारायणप्रतिमा वर्तते तस्य प्रतिरूपम् उपरि वज्रकिरीटः। वैरमुडी इत्युक्ते वज्रकिरीटः। वज्रकिरीटं धृतः नारायणः सः। विठ्ठलपाण्डुरङ्गः रुकुमायी च गरुडवाहन। पुनः गणेशः अस्माकं गृहे सर्वत्र एकस्मिन् सोपाने अपि गणेशः नास्ति इति नास्ति, सर्वत्र अस्ति सः। श्रीरङ्गनाथस्वामी अत्र गजेन्द्रमोक्षस्य दृश्यं। गरुडवाहनः भगवान् महाविष्णुः गजेन्द्रं मकरतः मोक्षयिष्यति। तस्य गुरुवायूर्क्षेत्रस्य गुरुवायूरप्पन् इति कृष्णः अपि च गरुडवाहनः। उपरि कुबेरः ऐश्वर्यं प्राप्नोति, अतः तद् नारायणाय ददाति। श्रीनिवासकल्याणं। तत्र श्रीनिवासकल्याणं कल्याणविवाहस्य तस्य रूपं। तदनन्तरं श्रीवेङ्कटेश्वरस्य तिरुमले वासः। तत्र शिखरमपि वयं विमानगोपुरस्य शिखरमपि द्रष्टुं शक्नुमः। तदनन्तरं सङ्गीत तत् सेवा वयं वदामः तद् MS सुब्बलक्ष्मी सङ्गीतसेवा इति तस्य स्वरूपं। दसरा पुत्तलिकायाः प्रदर्शनस्य मुख्यपुत्तलिकाः द्रविडभाषायां मरुपाचि इति, कन्नडभाषायां मरदगुम्बे इति, पट्टदगुम्बे इत्यपि कथ्यते। ये वृक्षस्य आधारेण एव एतेभ्यः निर्माणं भवति। तत्र पाण्डुरङ्गविठ्ठलस्य रूपम्, अत्र वेङ्कटेश्वरपद्मावती रूपम् इति सर्वं वयं पश्यामः। अनन्तरं सूर्यवंशस्य किञ्चित् कथां वयं शृण्मः। सूर्यभगवान्, अरुणः, अश्वाः च दृष्ट्वा अत्र रामायणस्य प्रसङ्गं, विश्वामित्रस्य यज्ञे ताटकवधं। तत्र ताटका उपरि राक्षसः अस्ति, तस्याः वधं करोति, नाशं करोति रामः। रामस्य हस्ते धनुर्बाणं वयं पश्यामः। तदनन्तरं सीतास्वयंवरम् अपि च तत्र वयं परशुराममपि पश्यामः। अयोध्यानन्तरं ते गुहां
मिलित्वा सरयुं तरन्ति तत्र तत् पश्यामः। सीतायाः अपहरणं यदा रावणं यत्नं कृत्वा सः सीता अपहरणं करोति तस्य लक्ष्मणः यदा युद्धे मूर्छितः भवति हनुमान् पर्वतम् आनीय तं रक्षति। तत्र सञ्जीविनी पर्वतम् आनयनस्ति हनुमान्। सर्वं समाप्य रामः पुनः अयोध्यां गत्वा सः पीठारोहणं करोति, राज्ञः भवति, राजः भवति। तत्र अनुग्रह रामः सर्वान् अनुगृहति। अत्र वयम् अयोध्या रूपं प्रतिरूपं पश्यन्तः स्मः। अयोध्या मन्दिरस्य प्रतिरूपं यत् अस्माकं गृहे एव निर्मितम्। इदम् अयोध्या रामस्य प्रतिरूपम्। एतदपि अस्माकं गृहे एव निर्मितम्। एतान् दृष्ट्वा आचार्यत्रयाणां शङ्कररामानुजमध्वानां दर्शनं कृत्वा तिरुवळ्ळुवर्, काञ्ची महापेरिवा, विवेकानन्द, रमणमहर्षि इत्यादीनां दर्शनं कृत्वा संगीत आचार्याणां दर्शनं कुर्मः। मुत्तुस्वामी दीक्षितर्, मुत्तಯ್ಯ भागवतर्, श्यामशास्त्रिगळ् इति एते। पुनः उपरि पुत्तलिकाकलशम् अपि च बालत्रिपुरसुन्दरी शिवस्य पुत्री इत्यपि कथ्यते। अतः अस्माकं मुख्यकलशस्थापनं यद्भवति तत्र इदं श्रीवैष्णवजनानां तेभ्यः आचार्याणां पुत्तलिकाः नम्माಳ್वार्स् इति कथ्यन्ते। अत्र गोदाजननं तुलसीवने लक्ष्म्याः जननं दृश्यते गोदारूपेण। तत्र तस्याः लक्ष्मीस्वरूपं सा मालां धृत्वा भगवतः अर्पणाय या माला सज्जिता भवति तां धृत्वा सा पश्यन्ती भवति। तदनन्तरं सा माला एव भगवान् स्वीकरोति स्वामी इति कथा। तदनन्तरं लक्ष्मी स्वरूपी सा गोदास्वरूपी सा लक्ष्मी पुनः भगवन्तं प्राप्नोति इति तदपि आण्डाळेव। अत्र नवरात्र्यां याम् अम्बां वयं नित्यं पूजयामः तस्याः नवविधदुर्गारूपा पश्यामः। लघु लघु पुत्तलिकाः एते तु करकुशलमेव, करे एव निर्मितानि लघु पुत्तलिकानि। वयं तत्र अन्यान् दृष्ट्वा एतासां मातृरूपाणां कियान् बृहत् अस्ति इति द्रष्टुं शक्नुमः। कति सुन्दरमिति अपि वयमत्र द्रष्टुं शक्नुमः। कीदृश कलाकृतिः अस्माकं जनाः निर्माणं कृत्वा तेभ्यः बहु प्रयत्नं कृत्वा एतेषां निर्माणं कुर्वन्ति इति। अत्र वयं यान् क्षेत्रान् गतवन्तः तत्रत्य पुत्तलिकान् प्रदर्शितवन्तः। अपि च शृङ्गेरी शारदाम्बा, अस्माकं जगदम्बा शारदाम्बा हंसवाहिनीरूपेण अस्माकं जगद्गुरुः आद्यशङ्कराचार्यः भगवत्पादानाम् अभिवन्दनं कृत्वा
अन्यान् पश्यामः। पञ्चतन्त्रप्रदर्शिनी, तत्र कूपे पतन् सिंहं वयं पश्यन्तः। अनन्तरं मूषकः सिंहं रक्षति। आम्लं द्राक्षाफलम् इति बालाः गायन्ति। शृगालः द्राक्षाफलं फलान् न खादितुं शक्नोति इति कारणात्। अन्यत् बकस्य काकस्य इत्येषां कथां वयम् अत्र दृष्ट्वा स्मरामः। पुनः विवाह उत्सवस्य, श्रीमन्तस्य, पुनः सरस्वती उत्तलिकां, सरस्वती पूजां यत् कृतं तस्याः इदं चित्रं मम अनुजा निर्मितवती आसीत्, दुर्गा चित्रं। पुनः गणेशः पठन् अस्ति। अत्र षष्ट्याब्दिपूर्तिः विषयः। पुनः अश्वत्थवृक्षस्य समीपे नागाराधनम्, अन्यदेवतानाम् आराधनं भक्ताः कुर्वन्तः सन्ति। एतान् एकस्मिन् स्थले वयं पश्यामः। एतावत्। पुनः इतः दक्षिणभागे कृष्णस्य कथान् वयं पश्यामः। तत्र विष्णुसहस्रनामं वदन् शिरशयी भीष्मपितामहः अत्र कृष्णस्य कथां पश्यामः। कृष्णजननं वसुदेवः सः कृष्णं नयति। पूतनीसंहारः, शकटासुरसंहारः, धेनुकासुरसंहारः इत्यादयः कृष्णलीलाविनोदः। तं कृष्णलीलम् अत्र वयं पश्यामः। दशावतारस्य भिन्न अवताररूपाणि पुनः अत्र दृश्यन्ते। उपरि अपि वयं कृष्णस्य विविधरूपान् पश्यन्तः स्मः। गीतोपदेशं कुर्वन् विश्वरूप भगवान् महाविष्णुः कृष्णः अर्जुनः च तत्र दृश्यन्ते। सत्यनारायणस्वामिनः उत्तलिकामपि तत्र वयं पश्यामः। भगवान् जगन्नाथस्य, वेणुगोपालस्वामिनः इत्यादयः कृष्णस्य भिन्नरूपाणि एतावत् वयं पश्यामः। तान् सर्वान् लिखन् महाभारत लेखकः, वाचकः वेदव्यास गणपति च अत्र व्यासगुहायां अत्र बहु गणेशरूपाणि वयं पश्यन्तः स्मः। सः आनन्देन सङ्गीतं श्रुत्वा निद्राति, सः एव वादयति, सः लिखति। भिन्नभिन्नरूपेण वेष्टीं धृत्वा तत्र नूतन पाश्चात्यवस्त्रान् धृत्वा नाट्यं कृत्वा एतादृशरूपाणि अन्यत्र एतान् बहु द्रष्टुं न शक्नुमः। अत्र एकं विचित्रं विनायकप्रतिमा, सः वयं पश्यन्तः स्मः।
तत्र पृष्ठतः अपि अस्ति, अत्र अग्रतः अपि अस्ति, पुरतः अपि अस्ति। उभयत्र गणेशस्य स्वरूपम् अत्र पश्यामः। भिन्नक्षेत्रेभ्यः दृश्यमानः विनायकस्य रूपाणि अपि अत्र दर्श्यते, अस्माभिः दृश्यते। गणेश सुब्रह्मण्यस्वामी उभौ मिलित्वा शिवाराधनं कुरुतः स्वानन्द गणपति बालगणपतिरूपेण अत्र पुनः स्वानन्दगणपति अन्य क्रीडान् क्रीडयन् विनायकः अपि अत्र दृश्यते। बहु स्वरूपाः, एकस्यैव बहु स्वरूपाः विनायकस्य। अत्र तान् सर्वान् वयं पश्यन्तः स्मः। पश्यन्तु, क्रिकेट् क्रीडामपि क्रीडयन् अस्ति विनायकः। तत्र भारतीयक्रीडापटवः, आस्ट्रेलिया क्रीडापटवः पुरातनम् आसीत् एतादृश वस्त्रवर्णम्। अम्पैर् अपि सः एव अस्ति। पश्यन्तु, विनायकः एव अस्ति। बहुविधदेशेषु लभ्यमानस्थानानां पुत्तलिकाः, तत्रत्य कलाकृतयः अत्र पश्यन्तः स्मः। तत्र USA, जपान्, आफ्रिका अपि च थैलाण्ड् इत्यादिषु क्षेत्रेषु यान् कलान् वयं पश्यामः, तान् सर्वान् अत्र वयं द्रष्टुं शक्नुमः। मैसूरु दसरा, विजयदशमी अवसरे मैसूरुनगरे यत् जम्बिसारी वर्तते, तादृशरूपेण अत्र जम्बिसारी इत्युक्ते शमीवृक्षं प्रति गमनं, जम्बिसारी। भिन्नरीत्या सद्यः जम्बूसवारी इति अभवत्। अत्र वयं पश्यन्तः स्मः, अम्बारी मा दुर्गा, अस्माकं कर्नाटकस्य चामुण्डेश्वरी। अत्र गजस्योपरि तस्याः गमनं पश्यन्तु। वाद्यकाराः सर्वे सङ्गीतवाद्याः अत्र सन्ति। गजा अश्वादि पशवः अपि वयमत्र पश्यन्तः स्मः, जनाः पश्यन्तः सन्ति। तादृशरूपेण दसरा प्रोसेशन् इति यत् कथ्यते तद्। अत्र भगवद्गीतायाः सारः, भगवान् कृष्णः एव सर्वेभ्यः जनकः, सर्वान् सः एव रक्षति इति कारणात् प्रदक्षिणं कुरुतः प्राणिनां सङ्ग्रहः घोरयुद्धस्य, कार्गिल् वार् इति कार्गिल् युद्धस्य एकं लघु चित्रणं मम मातुः निर्मितपुत्तलिकाः। अत्र गणेशस्वरूपं, रथं, मण्डपम् इत्यादीन् वयं पश्यन्तः स्मः। एतान् सर्वान् दृष्ट्वा पुनः अन्यत्र
ये सन्ति तान् पश्यामः। सरस्वती विवाह उत्सवस्य चन्नपट्ना इत्यादि क्षेत्रेषु लभ्यमाना शकटादि पुत्तलिकाः अत्र दृश्यन्ते। पीङ्गाणि इत्यादि बहुवर्षेभ्यः पूर्वम् एषा सरस्वती अस्माकं पूर्वजानां गृहम् आगतवती इति। प्रायः 80 वर्षाः भवेयुः तस्याः, नो चेत् तस्मात् उपरि वा भवेत्। तादृशः श्रेष्ठी जनाः अत्र व्यापारं कुरुतः सन्ति। पश्यन्तु, अत्र कृतिका नक्षत्राणां मध्ये कार्तिकेयस्य जननम्। अस्मिन् वर्षे इदम् अस्माकं गृहे दसरा पुत्तलिका प्रदर्शिनी। पुनः मिलामः। जय श्रीराम।